श्रीपादुकासहस्रं प्रतिप्रस्थानपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रशस्ते रामपादाभ्यां पादुके पर्युपास्महे आनृशंस्यं ययोरासीत् आश्रितेषु अनवग्रहं वृषातुरसहोदर प्रणयखण्डनस्वैरिणा पदेन किमनेन मे वनमिहावनादिश्चता इतीव परिहाय तन्निववृते स्वयं यत्पुरा पदत्रमिदमाद्रिये धृत जगत्त्रयं रङ्गिणः दशवदनविनाशं वाञ्छतो यस्य चक्रे दशरथमनघोक्तिं दण्डकारण्ययात्रा स च भरतविमर्दे सत्यसन्धस्त्वयासीत् रघुपतिपदरक्षे राजधानीं प्रयान्त्या अभ्युपेत विनिवृत्ति साहसा देवी रङ्गपति रत्नपादुके अत्यशेत भवति महीयसा पारतन्त्र्यविभवेन मैथिलीं अव्याहतां रघुपतेः वहतः प्रतिज्ञाम् अंसाधिरोहणरसे विहते धरण्याः पादान्निवृत्य भवति
पादान्निवृत्य भवति मणिपादरक्षे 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 स्पर्शं पदेन विगत स्पर्शं पदेन विगत स्पर्शं पदेन विगत व्यवधानखेदं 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 मन्त्राभिषेकविहरात् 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 भजता विशुद्धिं भजता विशुद्धिं भजता विशुद्धिं संस्कारवर्जनवशात् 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 अभिसंस्कृतेन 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 मूर्ध्ना निनाय भरतः मूर्ध्ना निनाय भरतः मूर्ध्ना निनाय भरतः मणिपादुके त्वां मणिपादुके त्वां मणिपादुके त्वां रामाज्ञया विनिहितामिव रामाज्ञया विनिहितामिव रामाज्ञया विनिहितामिव राज्यलक्ष्मीं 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 रक्षार्थमस्य जगतः रक्षार्थमस्य जगतः रक्षार्थमस्य जगतः मणिपादरक्षे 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 रामस्य पादकमलं रामस्य पादकमलं रामस्य पादकमलं समये त्यजन्त्याः समये त्यजन्त्याः समये त्यजन्त्याः किं दुष्करं तव विभूति किं दुष्करं तव विभूति किं दुष्करं तव विभूति परिग्रहो वा परिग्रहो वा परिग्रहो वा किं वा विदेहदुहितुः किं वा विदेहदुहितुः किं वा विदेहदुहितुः कृपणादशासा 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 सीता सकस्य सहसा सीतासखस्य सहसा सीतासखस्य सहसा चरणारविन्दात् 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 भक्त्या नते कृपपदा भक्त्या नते कृपपदा भक्त्या नते कृपपदा भरतोत्तमाङ्गे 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 आरुह्य नागमभितः आरुह्य नागमभितः आरुह्य नागमभितः भवती वितेन भवती वितेन भवती वितेन मायूरचामरभरम् मायूरचामरभरं मायूरचामरभरं मणिरश्मिजालैः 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 मूर्ध्ना मुकुन्दपदरक्षिणी मूर्ध्ना मुकुन्दपदरक्षिणी मूर्ध्ना मुकुन्दपदरक्षिणी बिभ्रतस्त्वां बिभ्रतस्त्वां बिभ्रतस्त्वाम् आविर्मदस्य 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 रघुवीरमदावळस्य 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 आमोदिभिः सपदि आमोदिभिः सपदि आमोदिभिः सपदि दानजलप्रवाहैः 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 लेभे चिरात् वसुमती लेभे चिरात् वसुमती लेभे चिरात् वसुमती रुचिरं विलेपम् रुचिरं विलेपं रुचिरं विलेपम् आशाप्रसादयितुम् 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 अम्ब तथा भवद्याम् अम्भ तदा भवत्याम् अम्भ तदा भवत्याम् दैवादकाण्ड
शरदीव दैवादकाण्डशरदीव दैवादकाण्डशरदीव समुत्थितायां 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 स्तोकावशेषसलिलाः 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 सहसा बभूवुः सहसा बभूवुः सहसा बभूवुः साकेतयौवत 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 विलोचनवारिवाहाः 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 कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।